श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। श्रीविघ्नेश्वराय नमः। ॐ प्रणो देवी सरस्वती वाचेभिर्वाचिनीवती धीर्नवमित्र्यवतु। श्रीसरस्वती नमः। ॐ सुमुखश्चैकरन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः। द्वादशीतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहेश प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य निराजते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे। ओम स्वस्ति श्री कृष्ण कृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः भूकर्णमण्डले शालिवाहनशकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवारी षष्ठिसंवत्सराणां मध्ये क्रोधिनामसंवत्सरस्य दक्षिणायने वर्षऋतौ श्रावणमासे कृष्णपक्षे अद्य तृतीयोपरिचतुर्थ्यायां तिथौ वासरस्तु बृहस्पतिवासरयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षेद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनापि पुण्यकर्म विशेषण इदानीन्तनमनुष्ये द्विजन्म विशेषं प्राप्तवतोः लीलावती नाम्न्याः भरणीनक्षत्रे मेषराशौ जातायाः गिरीशनामधेयस्य धनिष्ठानक्षत्रे जातस्य मालतेश्बेन्नूर्नामधेयस्य मघानक्षत्रे जातस्य राजेश्वरी नाम्न्याः पूर्वाभाद्रानक्षत्रे जातायाः गिरीशनामधेयस्य धनिष्ठानक्षत्रे जातस्य पुष्पावती नाम्न्याः पुष्यानक्षत्रे जातायाः केशवनायकनामधेयस्य पुनर्वसो नक्षत्रे जातस्य गुरुनाथबसप्प गुड्डतिनामधेयस्य कृत्तिकानक्षत्रे जातस्य मुनिकुमारनामधेयस्य मघानक्षत्रे जातस्य स्वामी नामधेयस्य अश्विनीनक्षत्रे जातस्य सतीशनामधेयस्य तेजस्नामधेयस्य विशाखानक्षत्रे जातस्य लोकेश नामधेयस्य अश्विनीनक्षत्रे जातस्य हरीश नामधेयस्य पुनर्वसो नक्षत्रे जातस्य विनायकनामधेयस्य मूलानक्षत्रे जातस्य यशोदानाम्न्याः मूलानक्षत्रे जातायाः चन्द्रशेखरनामधेयस्य रोहिणीनक्षत्रे जातस्य मञ्जुनाथनामधेयस्य मृगशिरानक्षत्रे जातस्य तिरुमलय्यनामधेयस्य विशाखानक्षत्रे जातस्य राजेशनामधेयस्य आर्द्रानक्षत्रे जातस्य तिप्पेस्वामिनामधेयस्य स्वातीनक्षत्रे जातस्य ज्ञानेशनामधेयस्य आर्द्रानक्षत्रे जातस्य राकेशनामधेयस्य चित्तानक्षत्रे जातस्य पूजानाम्न्याः हस्तानक्षत्रे जातस्य भरतनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य नागराजप्पनामधेयस्य स्वातीनक्षत्रे जातस्य प्रसन्ननामधेयस्य हस्तानक्षत्रे जातस्य उमेशनामधेयस्य कृत्तिकानक्षत्रे जातस्य श्रीरङ्गनामधेयस्य मूलानक्षत्रे जातस्य शिवजातप्पनामधेयस्य श्रवणानक्षत्रे जातस्य मनोहरनामधेयस्य मघानक्षत्रे जातस्य हनुमन्तराजप्पनामधेयस्य पुष्यानक्षत्रे जातस्य नन्दिनी नाम्न्याः अनुराधानक्षत्रे जातायाः सविता नाम्न्याः शतभिषानक्षत्रे जातायाः धनञ्जयनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य कृष्णवेणी नाम्न्याः मृगशिरानक्षत्रे जातायाः अरुणनामधेयस्य पुष्यानक्षत्रे जातस्य चरणकुमारनामधेयस्य रेवतीनक्षत्रे जातस्य रश्मि BR नामधेयस्य पुष्यानक्षत्रे जातायाः सीतानाम्न्याः धनिष्ठानक्षत्रे जातायाः नागरत्नमल्लिकार्जुननामधेयस्य मघानक्षत्रे जातस्य महेश केङ्गल्नामधेयस्य आश्लेषानक्षत्रे जातस्य जयन्ती नाम्न्याः उत्तराषाढानक्षत्रे जातस्य शशिकुमारनामधेयस्य श्रवणानक्षत्रे जातस्य गोवर्धनमूर्तिनामधेयस्य शतभिषानक्षत्रे जातस्य लक्ष्मीभास्करनाम्न्याः स्वातीनक्षत्रे जातायाः मोहननामधेयस्य अश्विनीनक्षत्रे जातस्य शशिकला नाम्न्याः पुष्यानक्षत्रे जातायाः प्रवीश नामधेयस्य उत्तराफल्गुनीनक्षत्रे जातस्य भवानी नाम्न्याः उत्तराषाढानक्षत्रे जातायाः शशि नामधेयस्य रेवतीनक्षत्रे जातस्य भैरप्प केवलनामधेयस्य
पूर्वाषाढानकृते जातस्य निरञ्जननामधेयस्य अनुराधानकृते जातस्य रामयन्नामधेयस्य रोहिणीनकृते जातस्य पुनीतकुमारनामधेयस्य स्थानकृते जातस्य बसवण्णनामधेयस्य भरणीनकृते जातस्य मंजुनाथनामधेयस्य मघानकृते जातस्य मल्लिकार्जुननामधेयस्य पूर्वाभाद्रानकृते जातस्य राघवेन्द्रनामधेयस्य अनुराधानकृते जातस्य आनन्दकुमारनामधेयस्य अश्विनीनकृते जातस्य रविनामधेयस्य अश्विनीनकृते जातस्य चिक्कहृदयनामधेयस्य चिक्कहैदय्यनामधेयस्य रेवतीनक्षत्रे जातस्य बसवराज शिवप्पकण्ठिनामधेयस्य भरणीनक्षत्रे जातस्य युवराजनामधेयस्य ज्येष्ठानक्षत्रे जातस्य कीर्तिनामधेयस्य आर्द्रानक्षत्रे जातस्य जगदीशनामधेयस्य उत्तराषाढानक्षत्रे जातस्य देवुनामधेयस्य अश्विनीनक्षत्रे जातस्य विनुता सतीशनामधेयस्य विशाखानक्षत्रे जातस्य प्रतापनामधेयस्य चित्तानक्षत्रे जातस्य आदित्यनामधेयस्य ज्येष्ठानक्षत्रे जातस्य सवितानाम्न्याः विशाखानक्षत्रे जातायाः विश्वनाथनामधेयस्य अश्विनीनक्षत्रे जातस्य शशिकुमारनामधेयस्य आर्द्रानक्षत्रे जातस्य सतीशनामधेयस्य स्वातिनक्षत्रे जातस्य लक्ष्मीनाम्न्याः अश्विनीनक्षत्रे जातायाः मडिवाळनामधेयस्य अश्विनीनक्षत्रे जातस्य काव्या मनोहरनायकनामधेयस्य आर्द्रानक्षत्रे जातस्य वीरेशगौडनामधेयस्य मूलानक्षत्रे जातस्य शिवकुमारनामधेयस्य पवननामधेयस्य श्रवणानक्षत्रे जातस्य रेवण्णनामधेयस्य रेवण्णजस्नामधेयस्य ज्येष्ठानक्षत्रे जातस्य शेखरनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य जट्टिप्पसिद्राजमूर्तिनामधेयस्य श्रवणानक्षत्रे जातस्य श्रीनिवासनामधेयस्य श्रवणानक्षत्रे जातस्य सुजाता शिवप्प बिसनाळनामधेयस्य श्रवणानक्षत्रे जातस्य रवितेजनामधेयस्य उत्तराफल्गुनीनक्षत्रे जातस्य श्रुतिनाम्न्याः श्रवणानक्षत्रे जातायाः प्रेमानाम्न्याः श्रवणानक्षत्रे जातायाः किरणकुमारनामधेयस्य मृगशिरानक्षत्रे जातस्य महेशकुमारनामधेयस्य मघानक्षत्रे जातस्य राधानाम्न्याः चित्तानक्षत्रे जातायाः मुनिराजनामधेयस्य कृत्तिकानक्षत्रे जातस्य नवीननामधेयस्य अनुराधानक्षत्रे जातस्य मालती लमाणिनामधेयस्य नाम्न्याः मघानक्षत्रे जातायाः राजशेखरनामधेयस्य रेवतीनक्षत्रे जातस्य प्रवेशनामधेयस्य चित्तानक्षत्रे जातस्य मनोजनामधेयस्य मघानक्षत्रे जातस्य रेवतीनाम्न्याः स्वातिनक्षत्रे जातायाः स्वातिनाम्न्याः स्थानक्षत्रे जातायाः सौम्यश्रीनाम्न्याः शतभिषानक्षत्रे जातायाः सोमशेखर वन्दाल नामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य नेत्रानाम्न्याः अनुराधानक्षत्रे जातायाः भव्या अंजूनाम्न्याः ज्येष्ठानक्षत्रे जातायाः ऐरण्णनामधेयस्य स्वातिनक्षत्रे जातस्य सुरेशनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य रक्षितानाम्न्याः स्थानक्षत्रे जातायाः ज्योतिनाम्न्याः उत्तराषाढानक्षत्रे जातस्य लोकेशनायकनामधेयस्य उत्तराषाढानक्षत्रे जातस्य उमाक्षीनाम्न्याः अश्विनीनक्षत्रे जातायाः नागराजनामधेयस्य अनुराधानक्षत्रे जातस्य अक्षयनामधेयस्य कृत्तिकानक्षत्रे जातस्य सन्तोषकुमारनामधेयस्य ज्येष्ठानक्षत्रे जातस्य वीणानाम्न्याः रोहिणीनक्षत्रे जातायाः चिन्नम्मनामधेयनाम्न्याः रेवतीनक्षत्रे जातायाः नमिता मंजुनाथ मोगेरनामधेयस्य अनुराधानक्षत्रे जातस्य गट्टिकन्निनामधेयस्य स्वातिनक्षत्रे जातस्य कार्तिकनामधेयस्य अश्विनीनक्षत्रे जातस्य जनार्दनरावनामधेयस्य उत्तराषाढानक्षत्रे जातस्य वीरेशनामधेयस्य सिन्धूनाम्न्याः स्वातिनक्षत्रे जातायाः हरीशकुमारनामधेयस्य पुनर्वसुनक्षत्रे जातस्य वीरेशनामधेयस्य मृगशिरानक्षत्रे जातस्य विजयलक्ष्मीनाम्न्याः रोहिणीनक्षत्रे जातायाः नटेशनामधेयस्य अनुराधानक्षत्रे जातस्य राजानामधेयस्य उत्तराषाढानक्षत्रे जातस्य लक्ष्मीनाम्न्याः अश्विनीनक्षत्रे जातायाः सचिन्नामधेयस्य पुनर्वसुनक्षत्रे जातस्य आरोहि माण्ड्रे नामधेयस्य पूर्वाषाढानक्षत्रे जातस्य मोहिनीनाम्न्याः पूर्वाफल्गुनीनक्षत्रे जातस्य सुमानाम्न्याः शतभिषानक्षत्रे जातायाः नयनानाम्न्याः ज्येष्ठानक्षत्रे जातायाः नागप्पनामधेयस्य पुनर्वसुनक्षत्रे जातस्य सिद्धेशनामधेयस्य भरणीनक्षत्रे जातस्य सतीशनामधेयस्य उत्तराफल्गुनीनक्षत्रे जातस्य गणेशप्रियनामधेयस्य कृत्तिकानक्षत्रे जातस्य अभिनयनामधेयस्य आश्लेषानक्षत्रे जातस्य रक्षात्नामधेयस्य मूलानक्षत्रे जातस्य काव्यानाम्न्याः मृगशिरानक्षत्रे जातायाः भरतनामधेयस्य मूलानक्षत्रे जातस्य चन्द्रमोहननामधेयस्य उत्तराभाद्रानक्षत्रे जातस्य अशोक रामचंद्र निंगोले नामधेयस्य आर्द्रानक्षत्रे जातस्य श्रीकान्तनामधेयस्य उत्तराभाद्रानक्षत्रे जातस्य बसप्पनन्दिगोण्डनामधेयस्य स्थानक्षत्रे जातस्य प्रियाङ्कानाम्न्याः स्थानक्षत्रे जातायाः मंजुनाथनामधेयस्य मघानक्षत्रे जातस्य शिवानन्द मद्दिन्नवरनामधेयस्य दृष्टानक्षत्रे जातस्य हर्षवर्धननामधेयस्य अश्विनीनक्षत्रे जातस्य सुधाराणीनाम्न्याः पूर्वाफल्गुनीनक्षत्रे जातायाः प्रभावतीनाम्न्याः मृगशिरानक्षत्रे जातायाः हर्षवर्धननामधेयस्य पुनर्वसुनक्षत्रे जातस्य काव्यानाम्न्याः मृगशिरानक्षत्रे जातायाः
रङ्गस्वामिनामधेयस्य चित्तानक्षत्रेणातस्य लोकेशनामधेयस्य कृत्तिकानक्षत्रेणातस्य रञ्जित् कुमारनामधेयस्य चित्तानक्षत्रेणातस्य नागराजनामधेयस्य आश्लेषानक्षत्रेणातस्य कार्तिक आदित्यबालाजनामधेयस्य अनुराधानक्षत्रेणातस्य लक्ष्मीनाम्न्याः अश्विनक्षत्रेणाताजाः हरीशगौडनामधेयस्य वरसोनक्षत्रेणातस्य रश्मि रविगौडरनामधेयस्य भरणीनक्षत्रेणातस्य रघुनामधेयस्य ज्येष्ठानक्षत्रेणातस्य लोकेशनामधेयस्य रोहिणीनक्षत्रेणातस्य दिलीप कुमारनामधेयस्य अनुराधानक्षत्रेणातस्य अरुणानाम्न्याः कृत्तिकानक्षत्रेणाताजाः श्रीकरनामधेयस्य स्थानक्षत्रेणातस्य प्रेमा रमेशनामधेयस्य स्थानक्षत्रेणातस्य सतीश कुम्बारनामधेयस्य अश्विनक्षत्रेणातस्य रुद्रेशनामधेयस्य शतभिषानक्षत्रेणातस्य सिन्धु हेमानाम्न्याः पुष्यानक्षत्रेणाताजाः राधा पाण्डोभट्टिनामधेयस्य चित्तानक्षत्रेणातस्य जयशङ्करमूर्तिनामधेयस्य दृष्टानक्षत्रेणातस्य नागेशनामधेयस्य रुदाधानक्षत्रेणातस्य वेङ्कटेश डी नामधेयस्य मृषरानक्षत्रेणातस्य वीरेश हिरेमठनामधेयस्य मूलानक्षत्रेणातस्य चन्द्रशेखरनामधेयस्य रेवतीनक्षत्रेणातस्य जगदीश नामधेयस्य स्थानक्षत्रेणातस्य भाग्यम्मानाम्न्याः मूलानक्षत्रेणातायाः हरीशनामधेयस्य मघानक्षत्रेणातस्य यशवन्तनामधेयस्य ज्येष्ठानक्षत्रेणातस्य श्रीशैलानाम्न्याः अश्विनक्षत्रेणातस्य मंजुनाथनामधेयस्य मघानक्षत्रेणातस्य संदेश जी नामधेयस्य श्रवणानक्षत्रेणातस्य लोकेश कुमार नामधेयस्य भरणीनक्षत्रेणातस्य मुकुंद नामधेयस्य मूलानक्षत्रेणातस्य वेणुलतानाम्न्याः रोहिणीनक्षत्रेणातायाः रेणुकानाम्न्याः स्वातिनक्षत्रेणातायाः प्रभाकरनामधेयस्य स्थानक्षत्रेणातस्य नञ्जुबाबुनामधेयस्य अनुराधानक्षत्रेणातस्य प्रसादनामधेयस्य धनिष्ठानक्षत्रेणातस्य सुष्मानाम्न्याः रोहिणीनक्षत्रेणातायाः चन्द्रकुमारनामधेयस्य रेवतीनक्षत्रेणातस्य चेतनकुमारनामधेयस्य रेवतीनक्षत्रेणातस्य वनितानाम्न्याः रोहिणीनक्षत्रेणातायाः रम्यश्रीनाम्न्याः पुष्यानक्षत्रेणातायाः प्रशान्तनामधेयस्य उत्तराफल्गुनीनक्षत्रेणातस्य विश्वासनामधेयस्य पुष्यानक्षत्रेणातस्य सन्ध्यानाम्न्याः आर्द्रानक्षत्रेणातायाः जयकुमारनामधेयस्य उत्तराषाढानक्षत्रेणातस्य योगेशनामधेयस्य मूलानक्षत्रेणातस्य काशीनाथनामधेयस्य कृत्तिकानक्षत्रेणातस्य राघवेन्द्रनामधेयस्य चित्तानक्षत्रेणातस्य शिवकुमारनामधेयस्य अश्विनक्षत्रेणातस्य अरुणकुमारनामधेयस्य अश्विनक्षत्रेणातस्य पूजानाम्न्याः चित्तानक्षत्रेणातायाः लोकेशप्पनामधेयस्य भरणीनक्षत्रेणातस्य चन्द्रकलानाम्न्याः उत्तराभाद्रानक्षत्रेणातस्य प्रभाकरनामधेयस्य पूर्वाषाढानक्षत्रेणातस्य मंजुनाथ एस टी नामधेयस्य हस्तानक्षत्रेणातस्य मनोजकुमारनामधेयस्य मघानक्षत्रेणातस्य प्रदीपकुमारनामधेयस्य अनुराधानक्षत्रेणातस्य शरत्नामधेयस्य श्रवणानक्षत्रेणातस्य शरद शिवप्रसाद शेट्टरनामधेयस्य अश्विनक्षत्रेणातस्य सरितानाम्न्याः शतभिषानक्षत्रेणातायाः डङ्कणाचार्यनामधेयस्य पुनर्वसुनक्षत्रेणातस्य वरजाक्षीनाम्न्याः रोहिणीनक्षत्रेणातायाः षण्मुखप्पनामधेयस्य हस्तानक्षत्रेणातस्य सिद्धेशनामधेयस्य चित्तानक्षत्रेणातस्य जीवनगौडनामधेयस्य उत्तराषाढानक्षत्रेणातस्य श्रीशैलय्यनामधेयस्य आश्लेषानक्षत्रेणातस्य शान्त शिवानामधेयस्य अश्विनक्षत्रेणातस्य स्फूर्तिनाम्न्याः शतभिषानक्षत्रेणातायाः चेतनानाम्न्याः आश्लेषानक्षत्रेणातायाः लिङ्गराजनामधेयस्य भरणीनक्षत्रेणातस्य लिखित कौशिकनामधेयस्य कृत्तिकानक्षत्रेणातस्य गजेन्द्र यस नामधेयस्य हस्तानक्षत्रेणातस्य सूरजनामधेयस्य रेवतीनक्षत्रेणातस्य प्रवीण कुबेर घाली नामधेयस्य पुनर्वसुनक्षत्रेणातस्य कृष्णनामधेयस्य अश्विनक्षत्रेणातस्य स्पन्दना पाळेकरनामधेयस्य शतभिषानक्षत्रेणातस्य मोदिक नामधेयस्य पूराफल्गुनीनक्षत्रेणातस्य प्रवीण कुमार नामधेयस्य पुष्यानक्षत्रेणातस्य नन्दिनीनाम्न्याः अनुराधानक्षत्रेणातायाः तेजस्के नामधेयस्य विशाखानक्षत्रेणातस्य दिलीप नामधेयस्य अश्विनक्षत्रेणातस्य सागर नामधेयस्य श्रवणानक्षत्रेणातस्य पुरुषोत्तमनामधेयस्य स्थानक्षत्रेणातस्य रेखानाम्न्याः स्वातिनक्षत्रेणातायाः कुमार गुड्डप्परनामधेयस्य अश्विनक्षत्रेणातस्य पूजाप्रसादनामधेयस्य पोजूर्प्रसादनामधेयस्य विशाखानक्षत्रेणातस्य रामनाथराव नामधेयस्य अनुराधानक्षत्रेणातस्य लोकेश डी नामधेयस्य भरणीनक्षत्रेणातस्य गगनकृष्णनामधेयस्य धनिष्ठानक्षत्रेणातस्य नरेन्द्र जी नामधेयस्य अनुराधानक्षत्रेणातस्य दीपिकानाम्न्याः पुराभाद्रानक्षत्रेणातस्य शिवानन्दमहादेवनायकनामधेयस्य उत्तराषाढानक्षत्रेणातस्य राजेश्वरीनाम्न्याः चित्तानक्षत्रेणातायाः गुरुपादय्यपूजानामधेयस्य धनिष्ठानक्षत्रेणातस्य लोकेश जय नामधेयस्य भरणीनक्षत्रेणातस्य अरविन्दबाबुनामधेयस्य चित्तानक्षत्रेणातस्य हर्षिकानाम्न्याः
पुनर्वसो नक्षत्रे जातायाः शरत् नामधेयस्य श्रवण रोहिणी नक्षत्रे जातस्य षण्मुखाराध्य नामधेयस्य अर्धा नक्षत्रे जातस्य रविचन्द्ररेड्डी नामधेयस्य धनिष्ठा नक्षत्रे जातस्य हरीश मंजुनाथ नायक नामधेयस्य आश्लेषा नक्षत्रे जातस्य बसवराज शिवण्णवर्नामधेयस्य मूला नक्षत्रे जातस्य रघुनाथ पी नामधेयस्य कृत्तिका नक्षत्रे जातस्य अश्विनी मधु नाम्न्याः स्वाति नक्षत्रे जातायाः मीनाक्षी आसी नाम्न्याः वृषदा नक्षत्रे जातायाः अनिल नामधेयस्य भरणी नक्षत्रे जातस्य रोहित शशिकांत नारायण पट्नामधेयस्य आश्लेषा नक्षत्रे जातस्य कोमला वीरेश नामधेयस्य मनोसो नक्षत्रे जातस्य जगदीश नामधेयस्य भरणी नक्षत्रे जातस्य चंद्रकांत भीम भोसले नामधेयस्य पुष्या नक्षत्रे जातस्य शंकरगौड नामधेयस्य स्वाति नक्षत्रे जातस्य नीलम्म मल्लिकार्जुन पाटील नामधेयस्य पुष्या नक्षत्रे जातस्य मंजुनाथ नामधेयस्य आर्द्रा नक्षत्रे जातस्य चन्नबसय्य शेखरय्य हिरेमठ नामधेयस्य अस्मै नक्षत्रे जातस्य रविकुमार नामधेयस्य अस्मै नक्षत्रे जातस्य श्रीनाथ जयसी नामधेयस्य पुष्या नक्षत्रे जातस्य पुष्पांजलि नाम्न्याः हस्ता नक्षत्रे जातायाः आदर्श पी आर नामधेयस्य श्रवणा नक्षत्रे जातस्य मनु टी एस नामधेयस्य स्वाति नक्षत्रे जातस्य परशुराम रुद्रगुण्डप्प नामधेयस्य चनगुण्ड नामधेयस्य विशाखा नक्षत्रे जातस्य रमेश जी नामधेयस्य मृषरा नक्षत्रे जातस्य परिणीक्षित नामधेयस्य उत्तराषाढ नक्षत्रे जातस्य चैत्रा नाम्न्याः स्मे नक्षत्रे जातायाः बसय्य स्वामी नामधेयस्य पूर्वा फल्गुनी नक्षत्रे जातस्य अण्णय्य नामधेयस्य कृत्तिका नक्षत्रे जातस्य राघवेन्द्र तोडूर नामधेयस्य पूर्वाषाढ नक्षत्रे जातस्य महेश कुमार नामधेयस्य मघा नक्षत्रे जातस्य प्रकाश नामधेयस्य मृषरा नक्षत्रे जातस्य उषा चिदानंद नामधेयस्य कृत्तिका नक्षत्रे जातस्य हरीश नामधेयस्य मनोसो नक्षत्रे जातस्य नागराज नामधेयस्य तलेहदल्लि नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य राधा नाम्न्याः चित्ता नक्षत्रे जातायाः राकेश नामधेयस्य अनुराधा नक्षत्रे जातस्य पुष्पारही नामधेयस्य भिक्षलिनी नामधेयस्य पुष्या नक्षत्रे जातस्य राजवर्धन नामधेयस्य स्वाति नक्षत्रे जातस्य सतीश नामधेयस्य शतभिषा नक्षत्रे जातस्य मंजु नामधेयस्य वृषरा नक्षत्रे जातस्य जयदेव नामधेयस्य उत्तराषाढ नक्षत्रे जातस्य शिल्पायत नामधेयस्य श्रवणा नक्षत्रे जातस्य हेमंत नामधेयस्य अश्विनी नक्षत्रे जातस्य रमेश नामधेयस्य चित्ता नक्षत्रे जातस्य रुद्र अभिषेक नामधेयस्य स्वाति नक्षत्रे जातस्य यतीश यादीय नाम्न्याः नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य काव्या षडक्षरी नाम्न्याः पुनोसो नक्षत्रे जातायाः तेजस नामधेयस्य विशाखा नक्षत्रे जातस्य अनिल कुमार नामधेयस्य उत्तराभाद्रा नक्षत्रे जातस्य कोदंडराम आचार्य नामधेयस्य पुनर्वसो नक्षत्रे जातस्य प्रणाम शेट्टी नामधेयस्य आश्लेषा नक्षत्रे जातस्य अनिता करिवसप्प ऋषिका नाम्न्याः पुष्या नक्षत्रे जातायाः वाणी नाम्न्याः रोहिणी नक्षत्रे जातायाः ममता नागेश कुमार जातायाः मघा नक्षत्रे जातायाः महादेवय्य मधु नाम्न्याः अस्मै नक्षत्रे जातायाः विश्वनाथ नामधेयस्य रोहिणी नक्षत्रे जातायाः हरिप्रिया नाम्न्याः पुनसो नक्षत्रे जातायाः गायत्री लक्ष्मीपति नाम्न्याः ज्येष्ठा नक्षत्रे जातायाः नागराज मल्लिकार्जुन शृणगार नामधेयस्य पुनसो नक्षत्रे जातस्य शिल्पा एचसी नाम्न्याः धनिष्ठा नक्षत्रे जातायाः भरत नामधेयस्य मूला नक्षत्रे जातस्य रम्या नाम्न्याः पुनसो नक्षत्रे जातायाः अमृतेश नामधेयस्य अश्विनी नक्षत्रे जातस्य ईरण्ण दयण्ण पूजार नामधेयस्य धनिष्ठा नक्षत्रे जातस्य विद्या नाम्न्याः उत्तराभाद्रा नक्षत्रे जातायाः रंगस्वामी नामधेयस्य धनिष्ठा नक्षत्रे जातस्य उमेश नामधेयस्य कृत्तिका नक्षत्रे जातस्य गिरीश राज नामधेयस्य स्वाति नक्षत्रे जातस्य रेवप्प नामधेयस्य स्वाति नक्षत्रे जातस्य अनामिका नामधेयस्य हस्ता नक्षत्रे जातस्य गणेश नामधेयस्य अश्विनी नक्षत्रे जातस्य देवराज नामधेयस्य आश्लेषा नक्षत्रे जातस्य मंजू हेच नामधेयस्य मघा नक्षत्रे जातस्य सौम्या नाम्न्याः पूर्वाभाद्रा नक्षत्रे जातस्य नवीन नामधेयस्य अनुराधा नक्षत्रे जातस्य संतोष नामधेयस्य उषा नक्षत्रे जातस्य काव्यासी आर नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य मुरली नाम्न्याः मुरली नामधेयस्य पुनर्वसो नक्षत्रे जातस्य प्रसाद नामधेयस्य बालय मंगल नामधेयस्य हस्ता नक्षत्रे जातस्य मंजुला दत्तमणि नामधेयाः श्रवणा नक्षत्रे जातायाः दिनेश नामधेयस्य आश्लेषा नक्षत्रे जातस्य रोहित के नामधेयस्य भरणी नक्षत्रे जातस्य आकाश पाटील नामधेयस्य विशाखा नक्षत्रे जातस्य अभिरंजन नामधेयस्य पुनसो नक्षत्रे जातस्य मंजुनाथ नामधेयस्य नक्षत्रे जातस्य दुड्ड बसवराज नामधेयस्य अनुराधा नक्षत्रे जातस्य महेश नामधेयस्य धनिष्ठा नक्षत्रे जातस्य विकारो कोल्वेकर नामधेयस्य हस्ता नक्षत्रे जातस्य अक्षित नामधेयस्य कृत्तिका नक्षत्रे जातस्य अनिता नाम्न्याः पूर्वाभाद्रा नक्षत्रे जातस्य भास्कर पूजानी नामधेयस्य मघा नक्षत्रे जातस्य नेहा पाटील नामधेयस्य
अनुराधा नक्षत्रे जातायाः रोहिणी नाम्न्याः रोहिणी नक्षत्रे जातस्य दुर्गाकुमार नामधेयस्य नक्षत्रे जातस्य श्वेता नाम्न्याः वृषभा नक्षत्रे जातायाः शिवराज नामधेयस्य श्रवणा नक्षत्रे जातस्य रूपा नाम्न्याः स्वाति नक्षत्रे जातायाः विजय हेगडे नामधेयस्य अश्विनी नक्षत्रे जातस्य भास्कर महारुद्रप्प बडिगेर नामधेयस्य रेवती नक्षत्रे जातस्य प्रशांत नामधेयस्य पूर्वाषाढा नक्षत्रे जातस्य युवराज नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य अक्कमहादेवी कुंभार नामधेय नाम्न्याः उत्तराभाद्रा नक्षत्रे जातायाः विजय जोशी नामधेयस्य विशाखा नक्षत्रे जातस्य राजेन्द्र स्वामी दिवान नामधेयस्य चित्ता नक्षत्रे जातस्य शिवशंकर नामधेयस्य चित्ता नक्षत्रे जातस्य कौशिक श्रीनंद षडक्षरी नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य BS पाटिल नामधेयस्य मूला नक्षत्रे जातस्य नवीन कुमार नामधेयस्य राधा नक्षत्रे जातस्य राजशेखर नामधेयस्य पुष्या नक्षत्रे जातस्य जीवानंद नामधेयस्य अष्टेशा नक्षत्रे जातस्य श्वेता नाम्न्याः श्रवणा नक्षत्रे जातायाः राघवेन्द्र जोगी नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य तेजावती नाम्न्याः विशाखा नक्षत्रे जातायाः अनंतकुमार नामधेयस्य कृत्तिका नक्षत्रे जातस्य प्रदीप गंगापट्ट नामधेयस्य पुनर्वसु नक्षत्रे जातस्य अक्षय कुमार नामधेयस्य अनुराधा नक्षत्रे जातस्य शशि कुमार नामधेयस्य पुष्या नक्षत्रे जातस्य अभिषेक नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य हाले गौड नामधेयस्य रोहिणी नक्षत्रे जातस्य पुनीत नामधेयस्य स्था नक्षत्रे जातस्य नागराज नामधेयस्य श्रवणा नक्षत्रे जातस्य वेंकटेश नामधेयस्य मूला नक्षत्रे जातस्य नरेन्द्र के नामधेयस्य अनुराधा नक्षत्रे जातस्य परशिवमूर्ति नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य रघुनाथ नामधेयस्य चित्ता नक्षत्रे जातस्य सुदीप नामधेयस्य शतभिषा नक्षत्रे जातस्य निर्मला राजेश नामधेयस्य अनुराधा नक्षत्रे जातस्य गीता नाम्न्याः शतभिषा नक्षत्रे जातायाः विनोद कुमार नामधेयस्य रोहिणी नक्षत्रे जातस्य प्रकृति नाम्न्याः उत्तराफल्गुनी नक्षत्रे जातायाः वीरयस्वामी नामधेयस्य रोहिणी नक्षत्रे जातस्य श्वेता नाम्न्याः कृत्तिका नक्षत्रे जातायाः हेमंत नामधेयस्य पुष्या नक्षत्रे जातस्य सुमती नाम्न्याः वृणी नक्षत्रे जातायाः कुमारस्वामी नामधेयस्य आर्द्रा नक्षत्रे जातस्य हरीश नामधेयस्य पुष्या नक्षत्रे जातस्य बसवराज नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य विजयवर्धन नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य विजय महांतेश नामधेयस्य वृणी नक्षत्रे जातस्य प्रताप पूजारी नामधेयस्य पुष्या नक्षत्रे जातस्य वीरेश शांतय्य हिरेमठ नामधेयस्य रोहिणी नक्षत्रे जातस्य अनिता बंडिवड्डर नामधेयस्य कृत्तिका नक्षत्रे जातस्य दामोदर गोविंद नायक नामधेयस्य पूर्वाभाद्रा नक्षत्रे जातस्य नागेन्द्र कुमार नामधेयस्य ज्येष्ठा नक्षत्रे जातस्य अभिषेक नामधेयस्य कृत्तिका नक्षत्रे जातस्य नितिन नामधेयस्य अष्टेशा नक्षत्रे जातस्य हेमंत गौड नामधेयस्य कृत्तिका नक्षत्रे जातस्य आदर्श गबाडी नामधेयस्य मूला नक्षत्रे जातस्य अनामिकानां नामधेयस्य स्वाति नक्षत्रे जातस्य रवीन्द्र गुडगे नामधेयस्य मृगशिरा नक्षत्रे जातस्य उमेश नामधेयस्य अश्विनी नक्षत्रे जातस्य विनय नामधेयस्य पुष्या नक्षत्रे जातस्य सुमंत नामधेयस्य रोहिणी नक्षत्रे जातस्य भरत नामधेयस्य मूला नक्षत्रे जातस्य अशोक नामधेयस्य अश्विनी नक्षत्रे जातस्य चंद्रमोहन नामधेयस्य रेवती नक्षत्रे जातस्य अजय कुमार नामधेयस्य कृत्तिका नक्षत्रे जातस्य काव्या नाम्न्याः प्राचीना नाम्न्याः स्था नक्षत्रे जातायाः रेणुकप्प हलगी नामधेयस्य स्वाति नक्षत्रे जातस्य अभिषेक नामधेयस्य कृत्तिका नक्षत्रे जातस्य सुनंदा नागराज नामधेयस्य शतभिषा नक्षत्रे जातस्य नागराज नामधेयस्य पूर्वाफल्गुनी नक्षत्रे जातस्य किंचराज नामधेयस्य पुनर्वसु नक्षत्रे जातस्य सिद्धलिंगो नामधेयस्य शतभिषा नक्षत्रे जातस्य शिवमूर्ति शिल्पा नाम्न्याः मघा नक्षत्रे जातायाः ममता बाजी नाम्न्याः मघा नक्षत्रे जातायाः रेवण सिद्धप्प नामधेयस्य अश्विनी नक्षत्रे जातस्य रमेश नामधेयस्य चित्ता नक्षत्रे जातस्य जगदीश नामधेयस्य पूर्वाषाढा नक्षत्रे जातस्य लावण्या नाम्न्याः वृणी नक्षत्रे जातायाः विद्यालक्ष्मी नाम्न्याः रोहिणी नक्षत्रे जातायाः नंजप्प नामधेयस्य राधा नक्षत्रे जातस्य धनुष नामधेयस्य पुनर्वसु नक्षत्रे जातस्य अंबिका नाम्न्याः अश्विनी नक्षत्रे जातायाः रविकुमार नामधेयस्य उत्तराफल्गुनी नक्षत्रे जातस्य चंद्रप्प नामधेयस्य रोहिणी नक्षत्रे जातस्य विजया नाम्न्याः रोहिणी नक्षत्रे जातायाः मंजू दिलीप नामधेयस्य विशाखा नक्षत्रे जातस्य विमला वर्षिणी नाम्न्याः रोहिणी नक्षत्रे जातायाः अशोक नामधेयस्य पुनर्वसु नक्षत्रे जातस्य सुभाष शेट्टी नामधेयस्य श्रवणा नक्षत्रे जातस्य वी राघवेन्द्र नामधेयस्य पूर्वाषाढा नक्षत्रे जातस्य मुद्दु कृष्ण के आर नामधेयस्य धनिष्ठा नक्षत्रे जातस्य उमेश नामधेयस्य कृत्तिका नक्षत्रे जातस्य महादेव प्रकाश नामधेयस्य रोहिणी नक्षत्रे जातस्य चंद्रय्या नामधेयस्य रेवती नक्षत्रे जातस्य सागर नामधेयस्य पुष्या नक्षत्रे जातस्य रंगस्वामी गौड नामधेयस्य स्वाति नक्षत्रे जातस्य मालती रविकुमार नामधेयस्य मघा नक्षत्रे जातस्य लोकेश नामधेयस्य भरणी नक्षत्रे जातस्य गुरुराज नामधेयस्य रेवती नक्षत्रे जातस्य शशिधर नामधेयस्य अश्विनी नक्षत्रे जातस्य भरत नामधेयस्य पूर्वाषाढा नक्षत्रे जातस्य शरत नामधेयस्य श्रवणा नक्षत्रे जातस्य मानस शिवा नामधेयस्य
आश्लेषानकृतेजातस्य सिद्धराजनामधेयस्य पूर्व उत्तराषाढानकृतेजातस्य शरणप्पनामधेयस्य पूर्वाषाढानकृतेजातस्य बसवराजनामधेयस्य शतभिषानकृतेजातस्य नरेन्द्रनामधेयस्य आश्लेषानकृतेजातस्य शिवानन्दनामधेयस्य चित्तानकृतेजातस्य चेतन्नामधेयस्य स्नेहकृतेजातस्य शिवराजनामधेयस्य धनिष्ठानकृतेजातस्य मधुमतीनाम्न्याः मघानकृतेजातायाः देवराज आचार्यनामधेयस्य रेवतीनकृतेजातस्य शरत्नामधेयस्य पूर्वाभाद्रानकृतेजातस्य अश्विनी कुमारी नाम्न्याः अश्विनीनकृतेजातायाः अर्पितानाम्न्याः अश्लेषानकृतेजातायाः महेश नामधेयस्य पुष्यानकृतेजातस्य दिलीप जय नामधेयस्य विशाखानकृतेजातस्य चंद्रशेखर नामधेयस्य रेवतीनकृतेजातस्य राकेश नामधेयस्य स्थानकृतेजातस्य राधिका नाम्न्याः चित्तानकृतेजातायाः लता नाम्न्याः स्मेरकृतेजातायाः ममता नाम्न्याः मूलानकृतेजातायाः प्रभाकरनामधेयस्य धनिष्ठानकृतेजातस्य वेणुगोपाल नामधेयस्य हरिहरानकृतेजातस्य मंजुनाथ नामधेयस्य मघानकृतेजातस्य लोकेश नामधेयस्य प्रणीनकृतेजातस्य कुमारस्वामी नामधेयस्य रुद्रानकृतेजातस्य कृष्णप्रसाद नामधेयस्य परमसोनकृतेजातस्य विजयकुमार नामधेयस्य कृतिकानकृतेजातस्य कुमार नामधेयस्य हस्तानकृतेजातस्य महेश नामधेयस्य मूलानकृतेजातस्य सिन्धु नाम्न्याः श्रीनकृतेजातायाः युक्ता रवि नाम्न्याः ज्येष्ठानकृतेजातायाः अनुसूया शिवमठ नामधेयस्य पूर्वाषाढानकृतेजातायाः सुदीप नामधेयस्य शतविषानकृतेजातस्य शिवप्प नामधेयस्य भरणीनकृतेजातस्य राकेश नामधेयस्य धनिष्ठानकृतेजातस्य नितिन नामधेयस्य अनुराधानकृतेजातस्य शेखर मघानकृतेजातस्य राघवेन्द्र स्वातीनकृतेजातस्य अरुण नामधेयस्य रेवतीनकृतेजातस्य चंद्रशेखर आर्द्रानकृतेजातस्य लता नाम्न्याः पूर्वाभृगुणीनकृतेजातायाः महेश नामधेयस्य मघानकृतेजातस्य मेघा नाम्न्याः रोहिणीनकृतेजातायाः चरण नामधेयस्य स्मेरकृतेजातस्य मंजुला देवी नाम्न्याः श्रवणानकृतेजातायाः उषाराणी नाम्न्याः कृतिकानकृतेजातायाः प्रशांत उडुपा नामधेयस्य भरणीनकृतेजातस्य मोहन कुमार नामधेयस्य पूर्वाभृगुणीनकृतेजातस्य गणेश पालंकर नामधेयस्य भरणीनकृतेजातस्य शिल्पा नाम्न्याः अर्धनानकृतेजातायाः यमुनप्प हडपद नामधेयस्य चित्तानकृतेजातस्य गंगांबिका नाम्न्याः उत्तराषाढानकृतेजातायाः शिवराज नामधेयस्य स्वातीनकृतेजातस्य रंगराज नामधेयस्य चित्तानकृतेजातस्य श्वेता नाम्न्याः शतभिषानकृतेजातायाः हेमन्तकुमारी नाम्न्याः परमसोनकृतेजातायाः मालती नाम्न्याः शतभिषानकृतेजातायाः लक्ष्मीबाई नाम्न्याः मूलानकृतेजातायाः प्रवीण नामधेयस्य चित्तानकृतेजातस्य कुशा शरणर नामधेयस्य आर्द्रानकृतेजातस्य मधु नाम्न्याः रोहिणीनकृतेजातायाः ममता नाम्न्याः श्रीनकृतेजातायाः जगदीश नामधेयस्य उत्तराभाद्रानकृतेजातस्य विश्वनाथ राजशेखर मरगोडनमठ नामधेयस्य हस्तानकृतेजातस्य महालिंगस्वामी नामधेयस्य मघानकृतेजातस्य योगित नामधेयस्य मूलानकृतेजातस्य रक्षिता पद्मनाथ नामधेयस्य उत्तराषाढानकृतेजातस्य शयरा भानुनाम्न्याः शायरा भानुनाम्न्याः रेवतीनकृतेजातायाः महेश कुमार नामधेयस्य मघानकृतेजातायाः मुनि नरसिंहप्प नामधेयस्य मृगशिरानकृतेजातस्य वेंकटेश नामधेयस्य उत्तराषाढानकृतेजातस्य मुनिराज नामधेयस्य मघानकृतेजातस्य महादेव वैजूनूर नामधेयस्य रोहिणीनकृतेजातस्य बी नागेन्द्र कुमार नामधेयस्य हस्तानकृतेजातस्य शिवकुमार नामधेयस्य श्रवणानकृतेजातस्य रामचंद्र प्रभु नामधेयस्य मघानकृतेजातस्य हेमावती नाम्न्याः पुष्यानकृतेजातायाः रामचंद्र नामधेयस्य अनिल कुमार नामधेयस्य हस्तानकृतेजातस्य गंगाधर टिकारे नामधेयस्य मृगशिरानकृतेजातस्य जयप्रकाश नामधेयस्य आर्द्रानकृतेजातस्य जगदीश नामधेयस्य आर्द्रानकृतेजातस्य शशिकांत सदाशिव मिक्तार नामधेयस्य विशाखानकृतेजातस्य शिल्पा नाम्न्याः शुभनकृते शुभराशौजातस्य गौतम नामधेयस्य गौतम सुधाकर नामधेयस्य मिथुनराशौजातस्य प्रीतम नामधेयस्य वृश्चिकराशौजातस्य सुरेश बाबू नामधेयस्य वृषभराशौजातस्य अक्षता नाम्न्याः कर्काटकराशौजातस्य सागर नामधेयस्य कुंभराशौजातस्य कुशाल नामधेयस्य मिथुनराशौजातस्य काव्या नाम्न्याः कवना नाम्न्याः मिथुनराशौजातायाः महेश पाटिल नामधेयस्य तुलाराशौजातस्य गीता रवीन्द्र दुर्गा नामधेयस्य मकरराशौजातस्य शेषाद्रि नामधेयस्य वृश्चिकराशौजातस्य किशन नामधेयस्य वृश्चिकराशौजातस्य स्वप्ना नाम्न्याः कुंभराशौजातायाः
संतोष नामधेयस्य कर्काटकराशौ जातस्य अंबिका चंद्रशेखर दिन्नी नामधेयस्य मेषराशौ जातस्य विरूपाक्षप्प नामधेयस्य वृषभराशौ जातस्य रविकुमार बडिगेर नामधेयस्य कुंभराशौ जातस्य लावण्यानां याः मेषराशौ जातस्य जातायाः मंजुनाथ नामधेयस्य सिंहराशौ जातस्य मेघना अशोक नामधेयस्य सिंहराशौ जातस्य अरुण नामधेयस्य मीनराशौ जातस्य मल्लिकार्जुन नामधेयस्य कर्काटकराशौ जातस्य होन्नप्पगौड नामधेयस्य कर्काटकराशौ जातस्य प्रशांत करणे नामधेयस्य मीनराशौ जातस्य हेमानां याः वृश्चिकराशौ जातायाः आर्तिक शेट्टी नामधेयस्य वृश्चिकराशौ जातस्य संजूनां याः कुंभराशौ जातायाः रचनानां याः मीनराशौ जातायाः पवन नामधेयस्य चित्रगार नामधेयस्य कन्याराशौ जातस्य नवीन चित्रगार नामधेयस्य वृश्चिकराशौ जातस्य विक्रम नामधेयस्य वृषभराशौ जातस्य मुषदात् नामधेयस्य कर्काटकराशौ जातस्य दीपक नामधेयस्य रेवती नक्षत्रे मीनराशौ जातस्य प्रज्वल नामधेयस्य आश्लेषा नक्षत्रे कर्काटकराशौ जातस्य रमानंद सुल्ली नामधेयस्य श्रवणा नक्षत्रे मकरराशौ जातस्य रेणुकम्मानां याः स्वाति नक्षत्रे तुलाराशौ जातस्य मनोज नामधेयस्य सिंहराशौ जातस्य पूर्वा फल्गुनी नक्षत्रे जातस्य मंजुनाथ बीवी नामधेयस्य सिंहराशौ जातस्य शुभ नक्षत्रे जातस्य बसवराज नामधेयस्य भिक्षावनम्ब नामधेयस्य कर्काटकराशौ जातस्य यशु नामधेयस्य शतविशा नक्षत्रे कुंभराशौ जातस्य सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्य अभय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविध सौभाग्य प्राप्त्यर्थं विशेषतः सर्वेषाम् आस्तिक भक्त महाजनानां इह जन्मनि जन्मजन्मान्तरेषा ब्रह्महत्यासुरापान सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्म प्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्काय कर्मेन्द्रिय ज्ञानेन्द्रिय व्यापारैः कामक्रोधलोभमोहपदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेदधान्यरोप्य परुस्तेज शूद्र प्रेष्यत्व अंतहीन सख्यसुतत्यागदार विक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुर भाषण क्षेत्रहरणादि आतता जित्वदोष परिहारार्थं दत्तापहरण प्रेष्यत्व विघाटन पर वंचन पर निंदन पर धन पर दारापहरण मांसादि निषिद्ध भक्षण निमित्तानां गार्हस्थ्य पंचमहायज्ञादि अकरण निमित्तानां महापातकानां अतिपातकानां उपपातकानां संकलीकरणानां मलिनीकरणानां अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपरोदनार्थं महादेवादीनां प्रसादसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसादसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसादसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशतफलसिद्ध्यर्थं परेः कृतक्रियमाण करिष्यमाण सकल मन्त्रतन्त्रयन्त्रौषधविषचूर्णप्रयोग कृत्या जनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवजनिततापत्रयनिवृत्त्यर्थं गृहे वसतां विपदां चतुष्पदां च नीरोग्यशताजुष्यसिद्ध्यर्थं पुत्रपौत्रधनधान्य तेजोलक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थम् श्रीबसवेश्वर क्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्रीबसवेश्वर क्षेत्रे संकल्पित जीर्णोद्धार कार्याङ्गः निर्विघ्नेन परिसमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्ण अनुग्रह प्रसारसिद्ध्यर्थं बसवेश्वर सन्निधौ अतिरुद्रमहाजागमः प्रायश्चित्तमङ्गल शिवाराधनं च करिष्ये अक्षरकोटि जपयज्ञाराधनं कर्म करिष्ये।
ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। ॐ इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्थावदानिशकं सृजद्विश्वे देवासु उक्तवाचः पृथिवीमातर्मामाहिकं सेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु। ॐ शान्तिः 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 हरिः ॐ।